नवमः सर्गः सीताधर्मावेदनं सूतीक्ष्णेनाभ्यनुज्ञातं प्रस्थितं रघुनन्दनं हृद्यया स्निग्धया वाचा भर्तारमिदमब्रवीत् अधर्मस्तु सुसूक्ष्मेण विधिना प्राप्यते महान् निवृत्तेन तु शक्योऽयं व्यसनात् कामजादिह त्रीण्येव व्यसनान्यत्र कामजानि भवान्त्युत मिथ्यावाक्यं परमकं तस्मात् कुरुतरे उभे परदाराभिगमनं विना वैरञ्च रौद्रता मिथ्यावाक्यन्न ते भूतन्न भविष्यति राघव कुतोऽभिलषणं स्त्रीणां परेषां धर्मनाशनं तव नास्ति मनुष्येन्द्र न चाभूत्ते कदाचन मनस्यापि तथा राम न चैतद्विद्यते क्वचित् स्वदारनिरतस्त्वञ्च नित्यमेव नृपात्मजा धर्मिष्ठः सत्यसन्धश्च पितुर्निर्देशकारकः त्वयि सत्यञ्च धर्मश्च त्वयि सर्वं प्रतिष्ठितं तच्च सर्वं महाबाहो शक्यं धर्तुं जितेन्द्रियैः तव वश्येन्द्रियत्वञ्च जानामि शुभदर्शन तृतीयं यदिदं रौद्रं परप्राणाभिहिंसनं निर्वैरं क्रियते मोहात् तच्च ते समुपस्थितं प्रतिज्ञातस्त्वया वीरदण्डकारण्यवासिना ऋषीणां रक्षणार्थाय वधः संयतिरक्षसां एतन्निमित्तञ्च वनं दण्डका इति विश्रुतं प्रस्थितस्थं सह भ्रात्रा धृतबाणशरासनः ततस्त्वां प्रस्थितं दृष्ट्वा मम चिन्ताकुलं मनः त्वद्वृत्तं चिन्तयन्त्या वै भवेन्निःश्रेयसं महत् न हि मे रोचते वीरगमनं दण्डकान् प्रति कारणं तत्र वक्ष्यामि वदन्त्या श्रूयतां मम त्वं हि बाणधनुष्पाणिर्भ्रात्रा सह वनं गतः दृष्ट्वा वनचरान् सर्वान् कच्छित् कुर्याश्शरव्ययं क्षत्रियाणां च हि धनुः हुताशस्येन्धनानि च समीपतस्थितं तेजो बलमुच्छ्रयते भृशं पुरा किल महाबाहो तपस्वी सत्यवाक्शुचिः कस्मिंश्चित् भवेत् पुण्ये वने रातमृगद्विजे तस्यैव तपसो विघ्नं कर्तुमिन्द्रश्चचीपतिः खड्गपाणिरथा गच्छदाश्रमं भटरूपधृत् तस्मिंस्तदाश्रमपदे निशितः खड्ग उत्तमः सन्न्यासविधिना दत्तः पुण्ये तपसि निष्ठितः स तच्छस्त्रमनुप्राप्य न्यासरक्षणतत्परः वने तं विचरेत्येव रक्षन् प्रत्ययमात्मनः यत्र गच्छत्युपादातुं मूलानि च फलानि च न विनायाति तं खड्गं न्यासरक्षणतत्परः नित्यं शस्त्रं परिवहन् क्रमेण स तपोधनः चकार रौद्रीं स्वां बुद्धिं त्यक्त्वा तपसि निश्चयं ततः स रौद्रेऽभिरतः प्रमत्तो धर्मकर्षितः तस्य शस्त्रस्य संवासात् जगामनरकं मुनिः एवमेतत्पुरावृत्तं शस्त्रसंयोगकारणम् अग्निसंयोगवद्धेतुः उच्यते स्नेहाच्च बहुमानाच्च स्मारयेत्वान्न शिक्षये न कथञ्चन सा कार्या गृहीतधनुषा त्वया बुद्धिर्वैरं विना हन्तुं राक्षसान् दण्डकाश्रितान् अपराधं विना हन्तुं लोके वीरनमंस्यते क्षत्रियाणां तु वीराणां वनेषु निरतात्मनां धनुषा कार्यमेतावदार्तानामभिरक्षणं क्व च शस्त्रं क्व च वनं क्व च क्षात्रं तपः क्व च व्याविद्धमिदमास्माभिर्देशधर्मस्तु पूज्यतां तदार्यकलुषा बुद्धिर्जायते शस्त्रसेवनात् पुनर्गत्वा त्वयोध्यायां क्षत्रधर्मं चरिष्यसि अक्षयात् भवेत् प्रीतिः श्वशूरयोर्मम यदि राज्यं परित्यज्य भवेत्स्थनिरतो मुनिः धर्मादर्थः प्रभवते धर्मात् प्रभवते सुखं धर्मेण लभते सर्वं धर्मसारमिदं जगत् आत्मानन्नियमैस्तैस्थैः कर्षयित्वा प्रयत्नतः प्राप्यते निपुणैर्धर्मो न सुखाल्लभ्यते सुखं नित्यं शुचिमतिः सौम्य चरधर्मं तपोवने सर्वं हि विदितं तोभ्यं त्रैलोक्यमपि तत्त्वतः स्त्री चाबालदेतादुदाहृतं मे धर्मं च वक्तुं तव कः समर्थः विचार्य बुद्ध्या तु सहानुजेन यद्रोचते तत् कुर्माचिरेण इत्यार्षे श्रीमद्रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् अरण्यकाण्डे सीताधर्मावेदनं नाम नवमः सर्गः जानकीकान्तस्मरणं जय जय राम राम।